ब्रह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योररिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदसवामरुतः कृष्णीमातरः शुभं ज्यावानो विदथे कुजगमयः अग्निर्जिह्वा मनवः सूरचक्षसो विषवेनो देवा अवसागमनिः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वागुंसस्तनूभिर्व्यसेमहि देवहितं जदायो शतमेनो शरदो अन्ति देवा यत्रा नशकराज्जरसं तनूनाम सो यत्र पितरो भवन्ति मानो मध्यारिखतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितवं द्यौः शान्तिरन्तरिक्षगु शान्तिः पृथ्वी शान्तिराप शान्तिरोगदयः शान्तिवनपदयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि। हरि ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतिस्मृतवात्यतिष्ठदशाङ्गुल पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पाद्योऽस्य विश्वाभूतानि त्रिपादस्यामृतं त्रिपादोर्ध्व उदयित पुरुषः पादोषेहा भवत् पुनः ततो विख्वं वक्रा मत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्ज्ञात् सर्वभूतः संभृतं पृखदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च जे। ओम गुरु ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। मंत्राथा सफला सन्तु पूर्णा सन्तु मनोरथाः शत्रूणां बुद्धिनाशस्तु मित्राणां मुदयस्तवः।